श्री श्रीनरसिंहस्तोत्रं नारकाकृतं नारकाऊचू ॐ नमो भगवते तस्मै केशवाय महात्मने यन्नामकीर्तनात् सद्यो नरकाग्निप्रसामयति भक्तप्रियाय देवाय परस्मै हरये नमः लोकनाथाय शान्ताय यज्ञेशाय आधिमूर्तये अनन्ताय प्रमेयाय नरसिंहाय ते नमः नारायणाय गुरवे शङ्खचक्रगधापृते वेदप्रियाय महते विक्रमाय नमो नमः वराहाय प्रतयाय वेदाङ्गाय महीभृते नमो द्युतिमते नित्यं ब्राह्मणाय नमो नमः वामनाय बहुज्ञाय वेदवेदाङ्गधारिणे बलिबन्धनदक्षाय वेदपालाय ते नमः विष्णवे सुरनाथाय व्यापिने परमात्मने चतुर्भुजाय शुद्धाय शुद्धद्रव्याय ते नमः जामधग्न्याय रामाय दुष्टक्षत्रान्धकारिणे रामाय रावणान्ताय नमस्तुभ्यं महात्मने अस्मानुद्धर गोविन्द पूतिकन्थान् नमोऽस्तु ते इति श्रीनरसिंहपुराणे अष्टमोऽध्याये नारकाकृत श्रीनरसिंहस्तोत्रम् सम्पूर्णम्